सर्वव्यापिनमीशानं रुद्रं वै विश्वरूपिणम् एवं ध्यात्वा दिदक्षन्नक्तदाय धनमानभेमार्चनाभिलेखविधं याज्ञस्य अघोरविधिः अनष्टं छन्दः देवता नमः शिवायेति बीजान् नमः अग्निहोत्रात्मने हृदयाय नमः दर्शपूर्णमासात्मने शिरसे स्वाहा चातुर्मास्यात्मने शिखायै वषट् निरूढपशुबन्धात्मने कवचाय ज्योतिष्ठोमात्मने नेत्रत्रयाय औषट् सर्वकृत्वात्मने हस्त्राय वट् भूर्भुवपातालनभस्तनासभव पदये नमः नमो नमो मृगयद्धस्वनद्धवो देवाय तशिदिकण्ठाय नमः क्षेम्याय नमः पुरुषज्ञाय तैजाय नमः भोज्याय दावधान्याय नमो वन्याय गग्याय नमः सवाय प्रदिशवाय नमः आशुषेणाय चाशुरथाय नमः शूराय दावभिन्ददे नमो नन्दभ्याय भोजागं दर्शनिधा रुद्राविदस्थिरे तेजागं नृपदे नमो रुद्रेभ्यो ये पृथक्निक्षेदे दिविदेशास्तेभ्यो दश प्राचीर दश दक्षिणाद्यं नमाभिर्देवमसुरं तमस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विद्महे जगं शिवाभिमः देवदेवाय महादेवाय विनायकाय विघ्नराजाय गौरीपुत्राय गणेशराय स्कन्दाय अभ्यजाय भूदाय दक्षाय अध्यक्षाय सर्वरे प्रियाय सर्वात्मका देवाय नमः ओम अनेकाच्युताय नमः ओम शिवाय नमः
नमः शुद्धाय नमः मुक्तिप्रियाय नमः शान्ताय नमः ब्रह्मचारिणे नमः दुबै मात्रयाय नमः मुनित्याय नमः भक्तविघ्न विनाशनाय नमः एकदन्ताय नमः चतुर्भागवे नमः चतुराय नमः शक्ति संयुताय नमः लंबोदराय नमः शूर्पकर्णाय नमः हरगे नमः ब्रह्मगुप्तमाय नमः कालाय नमः ग्रहपतये नमः कामने नमः सोमस्याहाग्निभोजनाय नमः वासाङ्कुशधराय नमः चङ्काय नमः पुनादिदाय नमः निरञ्जनाय नमः अगणपटाय नमः स्वयं सिद्धाय नमः सिद्धार्थितपदाम्बुजाय नमः बीजाभ्रमणाचक्ताय नमः वरदाय नमः सावो कान्ताय नमः ब्रह्मदेशोरर्चिताय पदातो ब्रह्मतदैत्यभयदाय नमः श्रीरङ्काय नमः विभुदेश्वराय नमः प्रभार्चिताय नमः हृदये नमः स्थूलदण्डाय नमः अग्रण्ये नमः वीराय नमः वागीशाय नमः सिद्धिदायकाय नमः दूर्वाभिप्रियाय नमः अव्यक्तमूर्तये नमः अद्भुतमूर्तिपदये नमः शैलेन्द्र गणतोत्तंग केलनोत्सुक मानदाय नमः जलामन्य सुधासाराय नमः सिद्धमन्मथविग्रहाय नमः समस्त जगदाय नमः मायिने नमः मूषिकवाहनाय नमः दृष्टाय नमः तुष्टाय नमः प्रसन्नात्मने नमः सर्वसिद्धिप्रदायकाय नमः महागणपति श्री बालविनायक स्वामिने नमो नमः भवस्तदेवस्य गणनाथाय नमः सर्वस्तदेवस्य गणनाथाय नमः ईशानदेवस्य गणनाथाय नमः उग्रसदेवस्य गणनाथाय नमः रुद्रसदेवस्य गणनाथाय नमः भीमस्तदेवस्य गणनाथाय नमः मगधोदेवस्य गणनाथाय नमः महागणपति बालविनायक स्वामिने नमो नमः नानाविध परिमळ मंगलोत्पाञ्जलि समर्पयामि चंद्रमावा अवां पुष्पं पुष्पवान् प्रजावान् पुष्पान् धवते य एवं वेद यो मामायतनं वेद आयतनवान् भवते अग्निर्वा अवामायतन आयतनवान् भवते यो अग्निरायतनं वेद आयतनवान् भवते आपो वा अग्निरायतनं आयतनवान् भवते एवं वेद यो मामायतनं वेद आयतनवान् भवते चंद्रमावा अवामायतन आयतनवान् भवते यश्चन्द्रमसायतनं वेद आयतनवान् भवते आपो वै चंद्रमस आयतनवान् भवते एवं वेद यो मामायतनं वेद आयतनवान् भवते असौ वै आयतनवान् भवते यो आयतनं वेद आयतनवान् भवते आपो वै आपसद आयतनवान् भवते एवं वेद यो आयतनं वेद आयतनवान् भवते वायुर्वा अवामायतनम् आयतनवान् भवते यो वायोरायतनं वेद आयतनवान् भवते आपो वै वायोरायतनवान् आयतनवान् भवते एवं वेद यो आयतनं वेद आयतनवान् भवते पर्जन्यो वा अपामायतनम् आयतनवान् भवति यः पर्जन्यस्यायतनं वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति य एवं वेद यो अपामायतनं वेद आयतनवान् भवति नक्षत्राणि वा अपामायतनम् आयतनवान् भवति आपो वै नमो वयं वै श्रवणाय गुरुमहे सर्वेता माय विज्ञानो कामेश्वरो वै श्रवणावदातो कुबेराय वै श्रवणाय
बालविनायक स्वामी नमः वेदोत्तमन्दोपाञ्जलिं समर्पयामि स्वर्णमङ्गजं समर्पयामि अग्निमेले पुरोहितं यज्ञस्य देवमर्पितम् ओजातं रत्नदातं हरिः ओम् वायवत्त देवो वत्सविदात् नागपजश्रेष्ठतमाय कर्मणे हरिः ओम् Diwan dulu ya. Main diwan. Apa nanti diwan? Ada.